જય શ્રી સ્વામિનારાયણ. આવો સૌ સાથે મળી ઘરે બેઠા લાભાન્વિત થઈએ. આપણ સર્વેને ભગવાન શ્રી હરિમાં પ્રીતિ થાય, તેમના સ્વરૂપની દ્રઢતા થાય. આપણું જીવન ધર્મ, જ્ઞાન, વૈરાગ્ય, ભક્તિથી સભર બને અને ભગવાન શ્રી હરિની પ્રસન્નતાના પાત્ર બનીએ. તેમજ વિશ્વ શાંતિ અને કોરોના મહામારી નિવારણ અર્થે તીર્થધામ સરદારને આંગણે ઉજવાયેલ શ્રી સ્વામિનારાયણ સંપ્રદાયના મહાન ગ્રંથરાજ શ્રીમદ સત્સંગી જીવન હોમાત્મક યજ્ઞ અનુષ્ઠાન પૂજ્ય સદ્ગુરુ સ્વામી શ્રી નિત્ય સ્વરૂપદાસજીના પાવન સાનિધ્યમાં વિદ્વાન સંતો દ્વારા સંસ્કૃત શ્લોક ગાન સાથે શાસ્ત્રોક્ત વેદોક્ત વિધિ સહ યોજાયેલ દ્વિમાસિક પાઠ પારાયણને માણીએ અને આપણે ઘરે બેઠા પુષ્પ અક્ષત વડે આહુતિ આપી. સહસ્રપાત સભૂમિકૌ સર્વત્ય સપ્રતપાત્યતિષ્ઠદશાંકુલમ ઉરુખ એવેતકૌ સર્વં જદભૂતં જશ્ચ ભાવ્યમ ઉતામૃતત્વશેષાનો જતન્નેનાતિરોહતિ એતાવાનસ્ય મહિમાતો જાયાશ્ચ પુરુષઃ પાદોસ્ય વિશ્વાભૂતાનિ ત્રિપાદસ્યામૃતં દિવિ ત્રિપાદોર્ધ્વ ઉદેત પુરુષઃ પાદોસ્યેહા ભવત પુનઃ તતો વિખ્વં વ્યક્રામત્સાશનાનશને અભિ તતો વિરાડ જાયત વિરાજો અધિપુરુષઃ સજાતો અત્યરિષ્ટત પશ્ચાદ ભૂમિમતો પુરઃ તસ્માદ્ધગ્યાત સર્વહૂતઃ સંભૃતં પ્રિખદાજ્યમ પશુસ્તાશ્ચક્રે વાયવ્યાનારણ્ય ગ્રામ્યાશ્ચ યે કૃષ્ણેન નિહતાઃ સાર્જુનેન રણેષુ યે પ્રવર્તયિષ્યન્ત્યસુરા સ્થિત્વધર્મં યદાક્ષિતો ધર્મદેવા તદા ભક્તાદ અહં નારાયણો મુનિઃ જનિષે કૌશલે દેશે ભૂમો હિ સામગો દ્વિજઃ મુનિશાપનૃતાં પ્રાપ્તા નૃષિંસ્તાત તથોદ્ધવમ તતો વીતાસુરેભ્યો સદ્ધર્મં સ્થાપયન્ન જ સદ્ધર્મં સ્થાપયન્ન જ. બોલો સ્વામિનારાયણ ભગવાનની જય. શ્રી હરિ કૃષ્ણ મહારાજની જય. શ્રી રાધારમણ દેવની જય. શ્રી લક્ષ્મી નારાયણ દેવની જય. શ્રી નર નારાયણ દેવની જય. શ્રી ગોપીનાથજી મહારાજની જય. શ્રી મદન મોહનજી મહારાજની જય. શ્રી કાષ્ટભંજન દેવની જય. અથ ચતુર્થ પ્રકરણે ષષ્ટિતમોધ્યાયઃ. શ્રી નારાયણ મુનિરુવાચ સ્વામિનારાયણાય સ્વાહા. ફાલ્ગુને માસી ફાલ્ગુન્યામ અર્જુનસ્ય તુ જન્મભે ચિક્રીડ રેવતે કૃષ્ણ સહતેન ચ યાદવૈઃ. સ્વામિનારાયણાય સ્વાહા. દોલારૂઢં સાર્જુનમ તમ યાદવા મુદિતાંતરાઃ સંપૂજ્યાંદોલયામાસુશ્ચિક્રીડુશ્ચદગ્રતઃ. સ્વામિનારાયણાય સ્વાહા. કૃષ્ણ યોરેતયોઃ પૂર્વં પ્રાદુર્ભાવશ્ચ ધર્મતઃ નર નારાયણાખ્યો ભૂત યોગેસ્મિન્નેવ પુત્રકો. સ્વામિનારાયણાય સ્વાહા. ધર્માશ્રયે નિબદ્ધાયામ દોલાયામ તમ સમર્ચ્ય ચ દેવ
आन्दोलयामासु रतः कार्योऽत्र चोत्सवः स्वामिनारायणाय स्वाहा सूर्योदये स्यान्न नक्षत्र आर्यम्ण यत्र तद्दिने कार्योदोलोत्सवः पूर्वे दिने तच्चेद्दिनद्वये स्वामिनारायणाय स्वाहा वसोत्सववत् कार्यं श्रीकृष्णस्यार्चनं त्विह नरनारायणार्चायां विशेषं वच्मि कञ्चन स्वामिनारायणाय स्वाहा प्रातः पूजां प्रकुर्वीत नर नारायण प्रभो उपचारैः षोडशभिर्महानीराजनेन च स्वामिनारायणाय स्वाहा शीतैः सूक्ष्मैश्च वासोभिः शीतैः सुरभिचन्दनैः शीतैः सुगन्धिभिः पुष्पैः पूजयेत् तुलसीदले स्वामिनारायणाय स्वाहा नैवेद्ये पायसं दद्यात् बदराणि फलानि च दोलायां दक्षिणास्यस्तं संस्थाप्यान्दोलयेत् पुमान् स्वामिनारायणाय स्वाहा मूर्तिः शिरा यदि भवेत् बालकृष्णं तदार्चकः स्थापयेत् तत्र दोलायां गीतवादित्रपूर्वकं स्वामिनारायणाय स्वाहा वासन्तिकेश्च पुष्पाद्यैस्तस्य कुर्वीत पूजनं ततो रङ्गगुलालेश्च क्रीडेयुर्भगवज्जनः स्वामिनारायणाय स्वाहा वसोत्सववज्ञेया क्रीडा मर्यादयात्र च दोलोत्सवस्य पद्यानि गापयेत् धर्मपुत्रयोः स्वामिनारायणाय स्वाहा निराजयित्वा दोलाया उत्तार्य स्वापयेत् प्रभुं भोजयित्वा हरिजनान् मुख्यो भुञ्जितपूजकः स्वामिनारायणाय स्वाहा ततो द्वितीयदिवसे मन्दिरं परिमार्जयेत् यथा रङ्गगुलालादिस्तिष्ठेल्लेषोऽपि न क्वचित् स्वामिनारायणाय स्वाहा वस्त्राणि च वितानादीन् सर्वांस्तान् क्षालयेत् तथा अन्यानि धारयेत् चेति विशेषोऽन्यत्तु पूर्ववत् स्वामिनारायणाय स्वाहा चैत्रशुक्लतृतीयायां कृतमाला नदीजले सत्यव्रतनृपस्याग्रे मत्स्यः प्रादुरभूत् हरिः स्वामिनारायणाय स्वाहा तृतीया मत्स्य पूजायां स्पृष्टा सूर्योदयं तु या सा ग्राह्याथोभयदिने व्यात्याब्दो पूर्वयुक्शुभा स्वामिनारायणाय स्वाहा तस्मिन् दिने वासुदेवं मत्स्यरूपेण पूजयेत् सौवर्णीमथवा शक्त्या मूर्तिं मत्स्यस्य कारयेत् स्वामिनारायणाय स्वाहा वामे शङ्खं गदां दक्षे दधदोष्ण्यर्धर्मानुषः मत्स्याकृतिरधो भागे मत्स्यः कार्योऽत्र पूजने स्वामिनारायणाय स्वाहा नैवेद्यदधिभक्तं च दध्यक्तान् वटकांस्तथा अर्पयेत् गापयेत् भक्तो मत्स्यजन्मकथामिह स्वामिनारायणाय स्वाहा एतावास्तु विशेषोऽत्र विधिरन्यस्तु नैत्यकः महानिराजनस्यान्ते भोजनं चात्र कीर्तितं स्वामिनारायणाय स्वाहा चैत्रे नवम्यां प्राक्पक्षे दिवा रुक्षे पुनर्वसौ उदये गुरुगौरां श्वः स्वोच्चस्थे ग्रहपञ्चके स्वामिनारायणाय स्वाहा मेषे पूषणि सम्प्राप्ते लग्ने कर्कटकहवये आविरासिद्धशरथात् कौसल्यायां परः पुमान् स्वामिनारायणाय स्वाहा अष्टमी वेदरहिता मध्याह् नव्यापिनी तिथिः नवम्येषा ग्रहीतव्या रामार्चन उपोषणे स्वामिनारायणाय स्वाहा मध्याह्नव्यापिनी चेत् स्यात् नवमी तु दिनद्वये अव्याप्ता वा भवेत् तर्हि ग्रहीतव्या परेव सा स्वामिनारायणाय स्वाहा विद्धाष्टम्या स रुक्षापि त्याज्येव नवमी तिथिः केवलापि परोपोष्य नवमी शब्दसङ्ग्रहात् स्वामिनारायणाय स्वाहा विद्यायास्तु क्षये प्राप्ते ग्रहीतव्यापि पूर्वयुक् कर्तव्य उपवासोऽत्र रामचन्द्रस्य चार्चनं स्वामिनारायणाय स्वाहा मुकुटं धारयेद् अत्र भगवन्तं रमापतिं पीताम्बरं धनुर्बाणौ हेमं कटिपटं तथा स्वामिनारायणाय स्वाहा नैवेद्ये केसरं भक्तं दद्यान्मौक्तिकलड्डुकान् शर्करां दधिदुग्धं च विधिरन्यस्तु नैत्यकः स्वामिनारायणाय स्वाहा अस्मिन् दिनेऽथ मध्याह्ने कृष्णं रामाख्यार्चयेत् हेमं वा कारयेद् रामं राजलक्षणलक्षितं स्वामिनारायणाय स्वाहा युवा प्रसन्नवदनः सिंहस्कन्दो महाबलः दीर्घबाहुद्वयः कार्यो रामो बाणधनुर्धरः स्वामिनारायणाय स्वाहा महापूजां तस्य कुर्वन् गीतवादित्रपूर्वकं श्रीरामजन्मपद्यानि भक्तो गायेच्च गापयेत् स्वामिनारायणाय स्वाहा उपवासव्रती रामं परह्यभ्यर्चतं पुनः सन्तर्प्य साधु विप्रांश्च भक्तः कुर्वीत पारणां स्वामिनारायणाय स्वाहा एकादशी मधौ शुक्ला विमलाख्या प्रकीर्तिता
महापूजां विधायात्र दोलामारोहयेत् प्रभुं स्वामिनारायणाय स्वाहा सुगन्धि पुष्पमय्यां तु तस्यां तं घटिकाद्वयम् आन्दोलयित्वा नीराज भक्त उत्तारयेत् ततः स्वामिनारायणाय स्वाहा विशेष इह चैतावान् अनन्यस्त्वेकादशी विधिः सामान्य इव विज्ञेयो व्रतग्रन्थनिरूपितः स्वामिनारायणाय स्वाहा वैशाखे शुक्लपक्षे च प्रतिपद्यब्धिमन्थने क्रियमाणे सुरेर्दैत्यैः प्रातः कूर्मो भवद्हरिः स्वामिनारायणाय स्वाहा ग्राह्या सूर्योदय व्याप्ता प्रतिपत्कूर्म पूजने दिनद्वये तद्व्याप्त्यादौ ग्राह्या परयुतैव हि स्वामिनारायणाय स्वाहा अत्र कूर्म स्वरूपेण वासुदेवं समर्चयेत् यद्वार्चकेन सोवर्णः कूर्मः कार्यः स्वशक्तितः स्वामिनारायणाय स्वाहा उत्तराङ्गं नराकारं पूर्वाङ्गं चास्य कूर्मवत् कार्यं च्वद्वो भुजौ तत्र कुर्यात् शङ्खं गदां तथा स्वामिनारायणाय स्वाहा तमर्चेत् सर्वतो भद्रे यथा लब्धोपचारकैः नैवेद्ये लड्डुकान् दद्यात् विधिरन्यस्तु नैत्यकः स्वामिनारायणाय स्वाहा इत आरभ्य नित्यं च प्रभोर्गङ्गोत्सवावधि अर्पयेत् पूजने पेयं चिञ्चावारिस शर्करं स्वामिनारायणाय स्वाहा नैवेद्ये चान्वहं दद्यात् शर्करां दधिचोत्तमम् अत्र कूर्मकथा गेया पूजनान्ते तु भोजनं स्वामिनारायणाय स्वाहा वैशाखस्य सिते पक्षे तृतीयायां पुनर्वसौ अह्नोष्टमे मुहूर्ते च राहो मिथुनराशिगे स्वामिनारायणाय स्वाहा स्वोच्चस्थे ग्रहषष्टके च जमदग्निस्तु योषिति वासुदेवो रेणुकायां प्रादुरासिद्धरातले स्वामिनारायणाय स्वाहा तृतीयैषा ग्रहीतव्या पूर्वाह्णव्यापिनी बुधैः दिनद्वये तद्व्याप्त्यादौ परा रामार्चने मता स्वामिनारायणाय स्वाहा अत्र भार्गवरूपेण वासुदेवस्य कारयेत् मध्याह्ने तु महापूजां ततः कुर्वीत भोजनं स्वामिनारायणाय स्वाहा अथवा पूजको हैमं निजशक्त्यनुसारतः कारयेत् परशुरामं तु रोषस्फारितलोचनं स्वामिनारायणाय स्वाहा द्विभुजं परशुहस्तं तं जटामण्डलमण्डितं पूजयेन् मण्डपे प्रागवत् गापयेत् तत्कथां तथा स्वामिनारायणाय स्वाहा इत आरभ्य नित्यं च स्नानयात्रावधि प्रभुं धारयेत् गन्धवासांसि वासांसि च सितान्यपि स्वामिनारायणाय स्वाहा ऊषीरतालवृन्तेश्च नवीनैः रम्यदर्शिनैः वीजयेत् प्रत्यहं देवं काले काले च पूजकः स्वामिनारायणाय स्वाहा नैवेद्ये प्रत्यहं दद्याद् रसमाम्रफलोद्भवं शर्करा चेति विज्ञेयो विशेषोऽन्यत्य नैत्यकं स्वामिनारायणाय स्वाहा वैशाखस्य चतुर्दश्यां सोमवारे निलक्षके अवतारो नृसिंहस्य जातो दैत्यवधाय हि स्वामिनारायणाय स्वाहा त्रयोदशी वेदहीना शुद्धा ग्राह्या चतुर्दशी शुद्धिकायां पूर्वस्यां विद्धायाश्च क्षयेतु सा स्वामिनारायणाय स्वाहा नरसिंहाभिधानेन कृष्णमत्र समर्चयेत् सुपचारिः प्रदोषे तु पूजान्तेऽपि न पारयेत् स्वामिनारायणाय स्वाहा निजशक्त्यनुसारेण पूजकः पुरुषोऽथवा सौवर्णं कारयेद्देवं नरसिंहं भयङ्करं स्वामिनारायणाय स्वाहा पीनस्कन्धकटिग्रीवं कृशमध्यं कृशोदरं सिंहाननं नृदेहं च सर्वाभरणभूषितं स्वामिनारायणाय स्वाहा ज्वालामालाकुलमुखं ललज्जिह्वोग्रदंष्ट्रकं हिरण्यकशिपोर्वक्षः पाटयन्तं नखैः खरैः स्वामिनारायणाय स्वाहा एवविधं नृसिंहं तं पूजयेन्मण्डपोत्तमे निवेदयेत् खाजकानि भूरिणि वटकानि च स्वामिनारायणाय स्वाहा नृसिंहजन्मपद्यानि गापयेत् पूजनोत्सवे एतावान् हि विशेषोऽत्र विधिरन्यस्तु पूर्ववत् स्वामिनारायणाय स्वाहा इत्थं मया फाल्गुनचैत्रराध मासोत्सवा मां कथिता हि पुत्रो ज्येष्ठेषु च श्रावणिकेथ मासे य उत्सवास्तद्विधिमाद्य वच्मि स्वामिनारायणाय स्वाहा इति श्रीमत्सत्सङ्गीजीवने नारायणचरित्रे धर्मशास्त्रे चतुर्थप्रकरणे वार्षिकव्रतोत्सवविधौ फाल्गुनचैत्रवैशाखोत्सवविधिनिरूपणनाम षष्टितमोऽध्यायः स्वामिनारायणाय स्वाहा अथ चतुर्थप्रकरणे एकषष्टितमोऽध्यायः श्रीनारायणमुनिरुवाच स्वामिनारायणाय स्वाहा
दशम्यां शुक्लपक्षे तु ज्येष्ठे मासी कुजेहनि अवतीर्णा भुवि स्वर्गात् हस्त्रक्षे च सरिद्धरा स्वामिनारायणाय स्वाहा। हरते दश पापानि तस्मात् दशहरा स्मृता इयं योगवशात् पूर्वा ग्राह्या वापि परातिथिः स्वामिनारायणाय स्वाहा। मलमासे त्वयं कार्या पूर्वस्मिन्नेव नोतरे उपचारैर्महद्भिस्तां लक्ष्मीमूर्ता विहार्चयेत् स्वामिनारायणाय स्वाहा। पुष्पैर्गन्धैश्च नैवेद्यैः फलैश्च दशसङ्ख्यया तथा दीपैश्च ताम्बूलैः पूजयेत् श्रद्धयार्चकः स्वामिनारायणाय स्वाहा। लक्ष्म्या मूर्तिर्न चेतर्हि हेमिं चारु चतुर्भुजां चन्द्रश्चेतां च दधतिं कुम्भाम्भोजे वराभये स्वामिनारायणाय स्वाहा। शीतवस्त्रां सिताभूषां प्रसन्नरुचिराननां गङ्गामूर्तिं विधायैव मध्याह्ने तां प्रपूजयेत् स्वामिनारायणाय स्वाहा। गङ्गाविभार्वपद्यानि गेयान्यत्र महोत्सवे पूजनान्ते च भुञ्जीत विधिरन्यस्तु नैत्यकः स्वामिनारायणाय स्वाहा। ज्येष्ठे मासि भवेत् ज्येष्ठा यस्मिन् नरकोदये दिने तत्राभिषेकविधिना स्नपनीयो रमापतिः स्वामिनारायणाय स्वाहा। जलेरुज्ज्वलपात्रस्थैर्निर्मलैश्च सचन्दनैः शङ्खेन स्नपयेत् कृष्णं मन्त्रैर्वेदपुराणगैः स्वामिनारायणाय स्वाहा। ततः पीतानि वासांसि धारयेद् रुक्मिणीपतिम् उष्णीशं पाटलं चैव भूषा नानाविधा अपि स्वामिनारायणाय स्वाहा। सुपं भक्तं पौलिकां च वटिकां क्वथिकां तथा व्यञ्जनानि च नैवेद्य यथा लब्धान्युपाहरे स्वामिनारायणाय स्वाहा। जलक्रीडनपद्यानि कृष्णस्यात्र जगापयेत् भुञ्जीत पूजनान्ते च विधिरन्यस्तु नैत्यकः स्वामिनारायणाय स्वाहा। आषाढशुक्ले नक्षत्रं पुष्यः सूर्योदये यदा तदा साश्चो रथः स्थाप्यः कृष्णस्याग्रे स्वलङ्कृतः स्वामिनारायणाय स्वाहा। वासांसि पीतरक्तानि धारयेत् भूषणानि च परिमेयानि हेतिस्तु श्रीपतिं हेम निर्मिताः स्वामिनारायणाय स्वाहा। नैवेद्ये दधि भक्तं च शर्करां गूढलड्डुकान् दद्यान्निराजनयित्वाथ बालकृष्णं रथे न्यसेत् स्वामिनारायणाय स्वाहा। धृत्वा भोगान् चतुर्वारं निराजोत्तारयेच्च तं गापयेद् रथयात्रां च विधिरन्यस्तु नैत्यकः स्वामिनारायणाय स्वाहा। शुचौ मासि प्रतिपदि द्वितीयायां च वातिथो वृषराष्ट्रे चन्द्रबले स्थाप्यादोला स्वलङ्कृता स्वामिनारायणाय स्वाहा। सायाह्ने प्रत्यहं कृष्णं बालं तत्र निधारयेत् निराजयित्वा द्वे नाड्यौ भक्त आन्दोलयेत् ततः स्वामिनारायणाय स्वाहा। नभः कृष्ण तृतीयायां निराज्योत्तारयेच्च तं दोला क्रीडान्वहं गेया विधिरन्यस्तु किनेत्यकः स्वामिनारायणाय स्वाहा। श्रावणे शुक्लपक्षे तु चतुर्थ्यां भौमवासरे मध्याह्ने ब्रह्मणो नस्तो वराहो जज्ञ ईश्वरः स्वामिनारायणाय स्वाहा। दीनद्वये तद्व्याप्त्यादो चतुर्थ्येषा परामता वासुदेवं तत्र चार्चेत् वराहाभिधयार्चकः स्वामिनारायणाय स्वाहा। धारयेत् तत्र वासांसि कौसुम्भानि रमापतिं नैवेद्ये पायसं दद्यात् वटकांश विशेषतः स्वामिनारायणाय स्वाहा। वराह जन्म पद्यानि गापयेद्यत्र उत्सवे पूजापि महती कार्या पूजनान्ते च भोजनं स्वामिनारायणाय स्वाहा। अथवा कारयेद् हैमं वराहं शक्तितः पुमान् नराङ्गं सुकरास्यं च मनाक्पीनं सुभीषणं स्वामिनारायणाय स्वाहा। चतुर्बाहुं गदा चक्र शङ्ख पद्म विराजितं स्तूयमानं मुनिर्गणे बद्धाञ्जलिभिरानते हि स्वामिनारायणाय स्वाहा। श्रीर्वामकर्पूरस्थास्य धरानन्तोपदानुगौ कर्तव्यौ च ततः पूजा मध्याह्नेस्य समाचरे स्वामिनारायणाय स्वाहा। श्रावणे शुक्लपक्षे तु स्वव्रतेकादशी दिने द्वादश्यां वा भगवते पवित्रं तु समर्पये स्वामिनारायणाय स्वाहा। हैमं रौप्यं च वा क्षौमं कौशं कौशयजं च वा ब्राह्मण्या कर्तितैः सूत्रे निर्मितं वापि तच्छुभं स्वामिनारायणाय स्वाहा। तत्रोत्तमं पवित्रं तु षष्ट्या सहस्यते स्त्रिभिः
सप्तम्या सहितं द्वाभ्यां शताभ्यां मध्यमं स्मृतं स्वामिनारायणाय स्वाहा साशितानि शतेनापि कनिष्ठं तत्समाचरेत् साधारण पवित्राणि त्रिभिः सूत्रैः समाचरेत् स्वामिनारायणाय स्वाहा उत्तमं तु शतग्रन्थि पञ्चाशद्ग्रन्थि मध्यमं कनिष्ठं तु पवित्रं स्यात् षट्स्त्रिंशद्ग्रन्थिशोभनं स्वामिनारायणाय स्वाहा अधमं नाभिमात्रं स्यात् ऊरुमात्रं तु मध्यमं श्रेष्ठं तु तज्जानुमात्रं प्रतिमाया निगद्यते स्वामिनारायणाय स्वाहा विशेष इह चेतावान् विधिरन्यत्तु नित्यवत् पूजनादि प्रकुर्वीत कमलाराधिकापतेः स्वामिनारायणाय स्वाहा कृष्णाष्टम्यां नभो मासे सोमत्याम् अजयात् प्रगे उद्धवस्वामिनः साक्षात् प्रादुर्भावो भवद्भुवि स्वामिनारायणाय स्वाहा अतोऽत्र स्वामिनो मूर्तिं हेमिं शक्त्या विनिर्मितां पूजयेत् सर्वतो भद्रे महापूजा विधानतः स्वामिनारायणाय स्वाहा मूर्तिः सा पीवरीकार्या द्विभुजा च सदंशुका विशालचारुनयना प्रसन्नमुखपङ्कजा स्वामिनारायणाय स्वाहा भक्तानुग्रह कृच्छान्ता करात् जपमालिका भक्तिश्चन्दन पुष्पादिः पूजिताति मनोहरा स्वामिनारायणाय स्वाहा स्वामिनो जन्म कर्माणि पूजा काले तु गापयेत् जन्माष्टम्युत्सवं कुर्यात् ततः स तु पुरोदितः स्वामिनारायणाय स्वाहा इत्येते वार्षिकः प्रोक्तः श्रीविष्णोरुत्सवा मया आवश्यकः सूतो नॄणाम् उद्धवाध्वनितिष्ठतां स्वामिनारायणाय स्वाहा एतेषु तत्तत्समये भूषा नैवेद्यवाससां भेदः पृथक् पृथक् प्रोक्तः सज्ञेयः सति वैभवे स्वामिनारायणाय स्वाहा देशकालधनादीनाम् आनुकूल्यं न यस्य तु पुंसो भवेत् स तु स्वस्य कुर्यात् शक्त्यनुसारतः स्वामिनारायणाय स्वाहा सति वित्ते तु न क्वापि शाठ्यं कुर्वीत पूरुषः श्रीविष्णुरुत्सवेष्वेषु तत्प्रसन्नत्वहेतुषु स्वामिनारायणाय स्वाहा उत्सवार्थं भगवत ऋणं कुर्वित न क्वचित् यतो भक्त्यर्पितेनासो पत्रेणापि प्रतुष्यति स्वामिनारायणाय स्वाहा स्थिरा वापि चला यस्य समीपे प्रतिमा भवेत् स पूजये स्वशक्त्या तां धर्मान् प्रोक्तान् समाचरन् स्वामिनारायणाय स्वाहा अत्र या कथिता पूजा श्रीविष्णोरुत्सवेष्विव तत्र मन्त्रासु विज्ञेयः स्वाधिकारानुसारिणः स्वामिनारायणाय स्वाहा कार्याद्विजातिभिः पूजा मन्त्रैर्वेदपुराणगैः शूद्रैः स्त्रीभिश्च सा कार्या नाम मन्त्रैरमापतेः स्वामिनारायणाय स्वाहा अहिंसा ब्रह्मचर्याद्यः पालनीयः प्रयत्नतः व्रताङ्गभूता नियमाः सर्वेष्वपि व्रतेष्विह स्वामिनारायणाय स्वाहा इत्थं भुवि करिष्यन्ति वैष्णवाये तु मानवाः तेति प्रिया रमा भर्तुः प्राप्स्यन्त्येव हि तत्पदं स्वामिनारायणाय स्वाहा सूरत उवाच स्वामिनारायणाय स्वाहा इत्थं निशम्य भगवद्गदितं यथावत् संवत्सरोत्सवविधिं विदिताखिलार्थो तौ भ्रातरो नरपते मुदितावभूतां तद्वच्च तं विदधतुः स्म तथा हतुः स्वान् स्वामिनारायणाय स्वाहा इति श्रीमत्सत्सङ्गी जीवने नारायणचरित्रे धर्मशास्त्रे चतुर्थप्रकरणे वार्षिकव्रतोत्सवविधौ ज्येष्ठाषाढश्रावणोत्सवविधिनिरूपण नाम 61तमोऽध्यायः स्वामिनारायणाय स्वाहा अथ चतुर्थप्रकरणे 62तमोऽध्यायः सुव्रत उवाच स्वामिनारायणाय स्वाहा अथेकदा तमासीनं कृतनित्यविधिं हरिं नत्वा प्रपच्छ गोपालानन्दो मुनिरुदारधिः स्वामिनारायणाय स्वाहा गोपालानन्द उवाच स्वामिनारायणाय स्वाहा श्रोतुमिच्छाम्यहं स्वामिन् साधूनां त्यागिनां हिनः त्वदाश्रितानां सर्वेषां धर्मानिह सविस्तरं स्वामिनारायणाय स्वाहा सुव्रत उवाच स्वामिनारायणाय स्वाहा इत्थं जिज्ञासुना धर्मांस्तेन पुष्टः स सत्पतिः प्रसन्नः कथयामास त्यागी धर्मान् शेषतः स्वामिनारायणाय स्वाहा श्रीनारायणमुनिरुवाच स्वामिनारायणाय स्वाहा
त्यागिनां मच्छ्रितानां ते धर्मान् वच्मि मुने शृणु सम्प्रदायानुसारेण यथा शास्त्रं हिताय वह स्वामिनारायणाय स्वाहा त्यागिनां परमो धर्मः श्रीकृष्णेऽखिलकारणे भक्तिरेकान्तिकी नित्यं तन्माहात्म्यावबोधयुक् स्वामिनारायणाय स्वाहा अधर्मवंश्या दोषास्तु प्रत्यूहः सन्ति तत्र हि धर्मवंशीर्गुणैर्जित्वा तान् साकार्यात्र साधुभिः स्वामिनारायणाय स्वाहा पञ्चेवावश्च जेतव्यः सन्ति दोषेषु तेष्वपि जीतेषु येषु सर्वे ते जीतः स्युर्नात्र संशयः स्वामिनारायणाय स्वाहा लोभः कामो रसास्वादः स्नेहो मानश्च पञ्चमः अन्तः शत्रव एते हि दुर्जेया विदुषामपि स्वामिनारायणाय स्वाहा सर्वदोषाकरा ह्येते भवन्तीति प्रयत्नतः विजेतव्यः सावधानस्त्यागवद्भिर्मुमुक्षुभिः स्वामिनारायणाय स्वाहा एकैकसंश्रिता दोषात् दर्श्यन्तेऽथ पृथक् पृथक् जये तेषामुपायाये साध्यः सौख्येन तेऽपि च स्वामिनारायणाय स्वाहा तत्र धर्मान्वयस्था दोषा ये लोभसंश्रितः आदितस्ते निरूप्यन्ते हातव्या निखिला अपि स्वामिनारायणाय स्वाहा लोभनिष्ठाः सन्ति दोषा महान्तो निरयप्रदाः अधिष्ठानं हि पापस्य लोभश्चाघप्रवर्तकः स्वामिनारायणाय स्वाहा लोभात् क्रोधः प्रभवति लोभात् कामः प्रवर्तते लोभान्मोहश्च मायाश्च मानश्च परतन्त्रता स्वामिनारायणाय स्वाहा स्वकन्यादिर्विक्रयश्च नीचस्यापि गृहे नृणां लोभेनैव हि वित्तादिर्मनुष्यस्य च विक्रयः स्वामिनारायणाय स्वाहा अक्षमा ह्रीपरित्यागः स्त्रीनाशो धर्मसंक्षयः चिन्तापकीर्तिदम्भश्च द्रोहो निन्दां च मत्सरः स्वामिनारायणाय स्वाहा अत्यागश्चातिहर्षश्च विकत्था कार्यकारिता अविश्वास तथा चौर्यं परदाराभिमर्शनं स्वामिनारायणाय स्वाहा दैन्यसाहसयोर्वेगो मृत्युवेगश्च दारुणः ईर्ष्यावेगश्च बलवान् मिथ्यावेगश्च दुर्जयः स्वामिनारायणाय स्वाहा रसवेगश्च दुर्वार्यः सर्वं लोभात् प्रवर्तते तस्मात् सर्वाणि पापानि लोभमूलानि निष्ठितं स्वामिनारायणाय स्वाहा सतां समागमेनेतान् दोषान् लोभगतान् हृदि स्वार्थज्ञानिति निश्चित्य त्यजेल्लोभं विचिक्षणः स्वामिनारायणाय स्वाहा जनको युवनाश्वश्च वृषादर्भिमुखा नृपाः लोभक्षयात् परं सौख्यं प्रापुस्तत्याज्य एव सः स्वामिनारायणाय स्वाहा लोभेनेकेन सर्वेऽपि शास्त्रज्ञत्वादयो गुणः दोषायन्ते हि विदुषां सोऽधिस्थं कथमाश्रयेत् स्वामिनारायणाय स्वाहा ईदृग्विधोऽप्यसौ लोभो यैरुपायैः समाश्रितैः जीयेत त्यागिभिस्तेथ कथ्यन्ते शिष्टसम्मताः स्वामिनारायणाय स्वाहा क्रियते वस्तुनो यस्य लोभस्त्वत् खलु नश्वरं यदर्थं क्रियते तच्च शरीरं क्षणभङ्गुरं स्वामिनारायणाय स्वाहा देहद्रव्याद्य सत्त्वेऽपि लोभात् कर्माणि यानि तु करोति तानि सत्यानि जायन्ते देहिनः खलु स्वामिनारायणाय स्वाहा ततस्ते हि कर्मभिर्नाना नरकान् प्रतिपद्यते श्वशूकरादियोनिश्च प्राप्नोत्येव पुनः पुनः स्वामिनारायणाय स्वाहा श्रोत्रप्रियग्राम्यवार्ता श्रुतौ लुब्धोऽपि नो भवेत् स्त्रीबालसूक्ष्मवस्त्रादि स्पर्शे लुब्धो भवेन्न च स्वामिनारायणाय स्वाहा स्त्रीस्वर्णभूषा सद्वस्त्र शोधवाटी गवादिके चक्षुः प्रियपदार्थे च नेव लुब्धो भवेत् क्वचित् स्वामिनारायणाय स्वाहा जिह्वा प्रिये च भक्ष्यादौ नानाविधरसान्विते नैव लुब्धो भवेत् क्वापि दोषदृष्ट्या विचक्षणः स्वामिनारायणाय स्वाहा सुगन्धितेलकुसुमचन्दनादो च कर्हिचित् घ्राणप्रिये पदार्थेऽपि लुब्धः स्यान्नेव बुद्धिमान् स्वामिनारायणाय स्वाहा पञ्चेन्द्रियाणामेवं वैरमणीयेषु पञ्चसु विषयेषु न लोब्धव्यम् इन्द्रियक्षोभकर्तृषु स्वामिनारायणाय स्वाहा पुमानिन्द्रियवृत्तिर्यो विषयेभ्योपकर्षति अनासक्तः स तु बुधैर्जितेन्द्रिय इतीर्यते स्वामिनारायणाय स्वाहा पञ्चेन्द्राण्यपि सदा मनः खल्वनुवर्तते एतान्याश्रित्य लोभाद्यः शत्रवः पीडयन्ति च स्वामिनारायणाय स्वाहा और यः स्वेन्द्रियाण्येव त्यागिनां सन्ति निश्चितं
विजेतव्यानि यत्नेत तान्येवातो मुमुक्षुभिः स्वामिनारायणाय स्वाहा जितेन्द्रियाणां संगेन हर्युपासनया तथा नित्यं च सद्विचारेण जीयन्ते ते मुमुक्षुभिः स्वामिनारायणाय स्वाहा प्रारब्ध निर्मितं यत्तद् अवश्यं सर्वदेहिभिः प्राप्यते तद्वृथा क्लेशो न कार्यो देहपुष्टये स्वामिनारायणाय स्वाहा अन्नवस्त्रादिना स्वस्य निर्वाहो यावता भवेत् यतेततावतः प्राप्त्यै वपुर्यद्धर्मसाधनं स्वामिनारायणाय स्वाहा यत्नोऽपि त्यागिना कार्यो वर्त्मनानेन नान्यथा स्वेरवृत्त्या तु नरकान् स प्राप्नोति न संशयः स्वामिनारायणाय स्वाहा षण्मासविधृतेर्जीर्णैर्गृहस्थाद्याचितैः श्रितैः एका शीतहरा कन्था वस्त्रखण्डेर्विनिर्मिता स्वामिनारायणाय स्वाहा कोऽपि न युगलं द्वे च तदाच्छादनवाससि एका च प्रच्छदपटि वस्त्रखण्डो बुगालनः स्वामिनारायणाय स्वाहा कर्णावधिः शिरष्टोऽपि चतुरस्रः शिरः पटः एतान्ययाचितैर्प्राप्तिर्निर्मितान्यं शुकैर्नवैः स्वामिनारायणाय स्वाहा पाकाय परिधानार्थम् एक और्णः पटस्तथा स्नातस्य शीतहर्त्येका जीर्णोर्णा नूतनाथवा स्वामिनारायणाय स्वाहा वस्त्रसङ्ग्रह एतावान् त्यागिनस्तु हितावहः तत्रोराण्यानि तूक्तानि कार्पासान्यं शुकानि वै स्वामिनारायणाय स्वाहा एतान्यप्यल्यत् मूल्यानि स्थूल्यानि च सितानि च धातु सूत्रविहीनानि ग्राह्याण्यवश्यके सति स्वामिनारायणाय स्वाहा सूक्ष्माणि च सधातूनि श्वेतवर्णेतराणि च दीयमानान्यपि त्यागी न गृह्णीयात् कदाचन स्वामिनारायणाय स्वाहा याञ्चा विनेच्छयान्येषाम् अलाभे नूत्नवाससः यावदर्थं जीर्णवासो याचेतेन न दोषभाक् स्वामिनारायणाय स्वाहा वस्त्राणि तान्यरुणया रञ्जितान्येव मृत्स्नया त्यागिना धारणीयानि न तु श्वेतानि कर्हिचित् स्वामिनारायणाय स्वाहा श्रीकृष्णार्चोपकरणं भवेदावश्यकं तु यत् तच्च स्नपनया पात्रादि त्यागी रक्षेद् धातुकं स्वामिनारायणाय स्वाहा सच्छास्त्रपुस्तकं तस्य लेखोपकरणानि च यथोपयुक्तमेवासौ त्यागी रक्षेन्न चाधिकं स्वामिनारायणाय स्वाहा काष्ठजं तुम्बिका वापि तेन पानीयपात्रकं तथाविधं भुक्तिपात्रम् उभे ग्राह्ये अरञ्जिते स्वामिनारायणाय स्वाहा त्यागी नैव च कुर्वीत सर्वथा वित्तसङ्ग्रहं स्वसत्ताकं च तत्कृत्वा परेणापि न रक्षये स्वामिनारायणाय स्वाहा येन येन पदार्थेन वस्त्रपात्रगवादिना उत्पद्येत धनं तं तं सङ्ग्रहीयान्न वे क्वचित् स्वामिनारायणाय स्वाहा चौर्यं कुर्यान्न च त्यागी कारयेन्नैव कर्हिचित् चोरैः सह वसेन्नैव न रक्षेत्स्वाश्रमे च तान् स्वामिनारायणाय स्वाहा फलं पुष्पं च धान्यादि यद्यत् स्वस्वामिकं भवेत् अयाचितं न तद्ग्राह्यं त्यागिना पापभीरुणा स्वामिनारायणाय स्वाहा क्षेत्रं च वाटिकां वापि न कुर्यात् कारयेन्न च निःक्षेपं च परस्यापि न रक्षेत् सर्वथा धनं स्वामिनारायणाय स्वाहा प्रोक्तेषु नियमेष्वेषु यदि स्यात् कस्यचित् च्युतिः तर्हि तस्य विधातव्यं त्यागिना निष्कृतं द्रुतं स्वामिनारायणाय स्वाहा कृतं स्यात् स्वेन यत्किञ्चित् दुष्कृतं लघु वा महत् वाच्यं त्रिचतुराणां तत्पुरतो महतां सतां स्वामिनारायणाय स्वाहा ततस्ते निष्कृतं ब्रूयुः स्वपापस्य यथा तथा आचरेत् प्रयतत् स्वामी देशकालानुसारतः स्वामिनारायणाय स्वाहा उक्ताधिकां शुकादाने नूतनवस्त्रस्य याचने सधातु सूक्ष्मश्वेतान्य बहुमूल्यांशुकग्रहे स्वामिनारायणाय स्वाहा सर्वश्वेतांशुकधृता भुक्ताधिकपरिग्रहे एतेष्वन्यतमे दोषे पादकृच्छव्रतं चरेत् स्वामिनारायणाय स्वाहा रक्षेद्वा रक्षयेद्द्रव्यं त्यागी स्वस्य परस्य वा यावन्त्यहानि स्वर्णादि तावन्त्युपवसत् शुचिः स्वामिनारायणाय स्वाहा अश्वादिवाहनं वापि गोमहिष्यादि वा मुनिः यावन्त्यहानि सारंक्षे तावन्त्युपवसेत् स च स्वामिनारायणाय स्वाहा चौर्यं कृतं फलादेश्चेत् तर्ह्युक्त्वा तत्सतां पुरः
तान् नमस्कृत्य साष्टाङ्गम् एकं चोपवसेद्दिनं स्वामिनारायणाय स्वाहा त्यागी यो नियम भ्रष्टः सत्वन्येस्त्वत्यागिभिर्धृतं बहिः स्वपङ्क्तिः कर्तव्यः सर्वथा तद्धितार्थिभिः स्वामिनारायणाय स्वाहा प्रायश्चित्तेन शुद्धः स्याद् यदा सन्मण्डले तदा ग्रहीतव्यः स तु त्यागी सद्बिर्धमपथस्थितैः स्वामिनारायणाय स्वाहा सत्संग विष्णु भक्तिभ्यां सहेतेर्नियमैः श्रितैः जीयते दुर्जयोप्येष लोभस्त्यागिभिरञ्जसा स्वामिनारायणाय स्वाहा जेतुं मया लोभिमेयुपायः प्रोक्ताश्च दोषा अपि तत्र येते कामस्य दोषा न तजयस्य वदाम्युपायान् मुनिवर्यतुभ्यं स्वामिनारायणाय स्वाहा इति श्रीमत्सत्सङ्गीजीवने नारायणचरित्रधर्मशास्त्रे चतुर्थप्रकरणे त्यागिधर्मेषु लोभदोषतज्जयोपायनिरूपण नाम 62तमोऽध्यायः स्वामिनारायणाय स्वाहा वर्णिवेशरमणीयदर्शनं मन्दहासरुचिराननाम्बुजं पूजितं सुरनरो तमेर्मुदा धर्मनन्दनमहं विचिन्तये। ओम श्री स्वामिनारायणाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री स्वामिनारायणाय नमः। श्री स्वामिनारायणाय स्वाहा। ओम श्री स्वामिनारायणाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री कृष्णाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री वासुदेवाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री नरनारायणाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री प्रभवे नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री भक्ति धर्मात्मजाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री अजन्मने नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री कृष्णाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री नारायणाय नमः। ओम श्री स्वामिनारायणाय ओम श्री हरये नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री हरि कृष्णाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री घनश्यामाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री धार्मिकाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री भक्तिनंदनाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री ब्रतधराय नमः। ओम श्री स्वामिनारायणाय ओम स्वाहा। श्री शुद्धाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री राधा कृष्ण इष्ट देवताय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री मरुत्सुत प्रियाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री काल भैरवाद्यति भीषणाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम जितेन्द्रियाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम जिताहाराय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री तीव्र वैराग्याय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री आस्तिकाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री योगेश्वराय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री योग कला प्रवृत्तये नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री धैर्यवते नमः। ओम श्री स्वामिनारायणाय ओम स्वाहा। श्री ज्ञानिने नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री परमंसाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री तीर्थकृते नमः। ओम श्री स्वामिनारायणाय ओम श्री स्वाहा। तीर्थिकार्चिताय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम क्षमानिधये नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम सदोनिद्राय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री ध्याननिष्ठाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री तपः प्रियाय नमः। ओम श्री स्वामिनारायणाय ओम स्वाहा। सिद्धेश्वराय नमः। ओम श्री स्वामिनारायणाय ओम स्वाहा। स्वतंत्राय नमः। ओम श्री स्वामिनारायणाय ओम स्वाहा। ब्रह्म विद्या प्रवर्तकाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री पाषण्डोच्छेदन पटवे नमः। ओम श्री स्वामिनारायणाय ओम स्वाहा। स्वस्वरूपाचलसिते नमः। ओम श्री स्वामिनारायणाय ओम स्वाहा। श्री प्रशांत मूर्तये नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम निर्दोषाय नमः। ओम श्री स्वामिनारायणाय ओम स्वाहा। श्री गुरुवादि मोहनाय नमः। ओम श्री स्वामिनारायणाय ओम श्री स्वाहा। अति कारुण्य नयनाय नमः। ओम श्री स्वामिनारायणाय ओम स्वाहा। श्री ऊर्ध्वार्ध्व प्रवर्तकाय नमः। ओम श्री स्वामिनारायणाय ओम स्वाहा। श्री महाव्रताय नमः। ओम श्री स्वामिनारायणाय ओम स्वाहा। श्री साधुशीलाय नमः। ओम श्री स्वामिनारायणाय ओम श्री स्वाहा। साधु विप्र प्रपूजकाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री अहिंसा यज्ञ प्रस्तोत्रे नमः। ओम श्री स्वामिनारायणाय ओम श्री स्वाहा। साकार ब्रह्म वर्णनाय नमः। ओम श्री स्वामिनारायणाय ओम श्री स्वाहा। स्वामी नारायणाय नमः। ओम श्री स्वामिनारायणाय ओम स्वाहा। श्री स्वामिने
नमः ओम श्री स्वामीनारायणाय ओम श्री स्वाहा कालदोषि निवारकाय नमः ओम श्री स्वामीनारायणाय ओम स्वाहा सत्शास्त्र व्यसनाय नमः ओम श्री स्वामीनारायणाय ओम स्वाहा सद्य समाधि स्थितिकारकाय नमः ओम श्री स्वामीनारायणाय ओम स्वाहा श्री कृष्णार्चा स्थापन कराय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री कौलद्विषे नमः ओम श्री स्वामीनारायणाय ओम स्वाहा श्री कवितारकाय नमः ओम श्री स्वामीनारायणाय ओम स्वाहा प्रकाश रूपाय नमः ओम श्री स्वामीनारायणाय ओम स्वाहा निर्दम्बाय नमः ओम श्री स्वामीनारायणाय ओम स्वाहा सर्वजीवितावहाय नमः ओम श्री स्वामीनारायणाय ओम श्री स्वाहा भक्ति संपोषकाय नमः ओम श्री स्वामीनारायणाय ओम श्री स्वाहा वाग्मिने नमः ओम श्री स्वामीनारायणाय ओम स्वाहा चतुर्वर्ग फलप्रदाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री निर्मत्सराय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री भक्तवर्मणे नमः ओम श्री स्वामीनारायणाय ओम स्वाहा बुद्धिदात्रे नमः ओम श्री स्वामीनारायणाय स्वाहा ओम अतिपावनाय नमः ओम श्री स्वामीनारायणाय ओम स्वाहा अमुद्रते नमः ओम श्री स्वामीनारायणाय ओम स्वाहा ब्रह्मधाम दर्शकाय नमः ओम श्री स्वामीनारायणाय ओम स्वाहा अपराजिताय नमः ओम श्री स्वामीनारायणाय ओम स्वाहा स्यासमुद्रांत सत्कीर्तये नमः ओम श्री स्वामीनारायणाय स्वाहा ओम शित संस्कृति मोचनाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम उदाराय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम सहजानंदाय नमः ओम श्री स्वामीनारायणाय ओम स्वाहा श्री साध्विधर्म प्रवर्तकाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री कंदर्प दर्पदलनाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री वैष्णव कृतुकारकाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री पंचायतन सन्मानाय नमः ओम श्री स्वामीनारायणाय ओम श्री स्वाहा नैष्ठिक व्रत पोषकाय नमः ओम श्री स्वामीनारायणाय ओम स्वाहा श्री प्रगल्भाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम निःस्पृहाय नमः ओम श्री स्वामीनारायणाय ओम स्वाहा सत्य प्रतिज्ञाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री भक्तवत्सलाय नमः ओम श्री स्वामीनारायणाय ओम स्वाहा अरोषणाय नमः ओम श्री स्वामीनारायणाय ओम स्वाहा दीर्घदर्शिने नमः ओम श्री स्वामीनारायणाय ओम स्वाहा शर्मविजयक्षमाय नमः ओम श्री स्वामीनारायणाय ओम स्वाहा निरहंकृते नमः ओम श्री स्वामीनारायणाय ओम स्वाहा अद्रोहाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम रुजवे नमः ओम श्री स्वामीनारायणाय ओम स्वाहा सर्वोपकारकाय नमः ओम श्री स्वामीनारायणाय ओम स्वाहा नियामकाय नमः ओम श्री स्वामीनारायणाय ओम स्वाहा उपशंसिते नमः ओम श्री स्वामीनारायणाय स्वाहा ओम विनयवते नमः ओम श्री स्वामीनारायणाय स्वाहा ओम गुरुवे नमः ओम श्री स्वामीनारायणाय स्वाहा ओम अजातवैरिणे नमः ओम श्री स्वामीनारायणाय स्वाहा ओम निर्लोभाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम महापुरुषाय नमः ओम श्री स्वामीनारायणाय ओम स्वाहा स्यात्मदाय नमः ओम श्री स्वामीनारायणाय ओम स्वाहा अखंडितार्ष मर्यादाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री व्यास सिद्धांत बोधकाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम मनोनिग्रह युक्तिज्ञाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम यमदूत विमोचकाय नमः ओम श्री स्वामीनारायणाय ओम स्वाहा पूर्णकामाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम सत्यवादिने नमः ओम श्री स्वामीनारायणाय स्वाहा ओम गुणग्राहिणे नमः ओम श्री स्वामीनारायणाय स्वाहा ओम गतस्मयाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम सदाचार प्रियतराय नमः ओम श्री स्वामीनारायणाय ओम स्वाहा पुण्य श्रवण कीर्तनाय नमः ओम श्री स्वामीनारायणाय ओम स्वाहा सर्वमंगल सद्रूप नाना गुण विचेष्टिताय नमः ओम श्री स्वामीनारायणाय ओम स्वाहा श्री स्वामी नारायणाय नमः ओम श्री स्वामीनारायणाय ओम श्री स्वाहा स्वामी नारायणाय नमः ओम श्री स्वामीनारायणाय ओम स्वाहा श्री स्वामी नारायणाय नमः ओम श्री स्वामीनारायणाय स्वाहा गुरु स्वामी प्रभु जय सदगुरु स्वामी सहजानंद दयाळु सहजानंद दयाळु बलवंत बहुनामी प्रभु जय सदगुरु स्वामी चरण सरोज तमारा वंदु कर जोड़ी प्रभु वंदु कर जोड़ी चरणे शीश धराथी चरणे शीश धराथी दुख नाख्या तोड़ी प्रभु जय सदगुरु स्वामी नारायण नर भ्राता द्विज कुल तनुधारी प्रभु द्विज कुल तनुधारी पामर पतित उधार्या पामर पतित उधार्या अगणित नर नारी प्रभु जय सदगुरु स्वामी नित्य नित्य नौतम लीला करताय अविनाशी
પ્રભુ કરતા અવિનાશી 68 તીરથ ચરણે 68 તીરથ ચરણે કોટી ગયા કાશી પ્રભુ જય સદગુરુ સ્વામી પુરુષોત્તમ પ્રગટનું જે દર્શન કરશે પ્રભુ જે દર્શન કરશે કાળ કર્મથી છૂટી કાળ કર્મથી છૂટી કુટુંબ સહિત તરશે પ્રભુ જય સદગુરુ સ્વામી આય અવસર કરુણાનિધિ કરુણા બહુ કીધી વાલે કરુણા બહુ કીધી મુક્તાનંદ કહે મુક્તિ મુક્તાનંદ કહે મુક્તિ સુગમ કરી સિદ્ધિ પ્રભુ જય સદગુરુ સ્વામી જય સદગુરુ સ્વામી પ્રભુ જય સદગુરુ સ્વામી સહજાનંદ દયાળુ સહજાનંદ દયાળુ બળવંત બહુનામી પ્રભુ જય સદગુરુ સ્વામી બોલો સ્વામિનારાયણ ભગવાનની જય। अगर ये वीडियो आपको पसंद आया हो तो लाइक करें और शेयर करना मत भूलिए। सब्सक्राइब करें सरदार कथा चैनल को और बेल आइकॉन पर क्लिक करना मत भूलिए लेटेस्ट वीडियो सबसे पहले पाने के लिए।